कथाः न जाने मुद्रास्ते तदपि च न जाने विलपनम् परं जाने मातस्त्वदनुसरणं क्लेशहरणम् विधेयज्ञानेन द्रविणविरहेणालसतया विधेया शक्यत्वात् तव चरणयोर्याचुतिरभूत् तदेतत्क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदन्नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचिता न वा दत्तं देहि द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविधविधसेवा कुलतया मया पञ्चाशीलेरधिकमपनीते तु वयसि इदानीं चेन्मातस्तव यदि कृपा नापि भविता निरालम्बोलम्बोदरजननि कन्यामि शरणम् श्वपाको जल्पाको भवति मधुपाको कमयिरा निरातङ्को रङ्गो विहरति चिरं कोटिकनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदम् जनः को जानीते जननि जपनीयं जपविधौ चिताभस्मालेपो गरलमशनं दिक्पटकरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपाली भूतेशो भजति जगदीशैकपदवीं भवानि वत्पाणि ग्रहणपरिपाटी फलमिदम् न मोक्षस्याकाङ्क्षा भववाञ्छापि च न मे न विज्ञानापेक्षा शशिमुखि सुखेच्छापि न पुनः अतस्त्वां संज्ञाते जननि जननं ज्ञातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जगतः नाराधितासि विधिना विविधोपचारैः किं रोक्षचिन्तनपरेण कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे धत्से कृपामुचितमं वरं तवैव आपत्सु मग्नस्मरणं तदीयं करोमि दुर्गे करुणार्णवेशी नैतच्छटत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति जगदम्ब विचित्रमत्र किम् परिपूर्णा करुणास्ति चेन्मयि अपराधपरम्परावशम् न हि माता समुपेक्षते सुतम् मत्समः पातकी नास्ति पापघ्नी त्वत्समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु।